अथ प्रज्ञा पारमिता हृदयसूत्रम्। ॐ नमः सर्वज्ञाय आर्यावलोकितेश्वर बोधिसत्त्वो गंभीरायाम् प्रज्ञा पारमितायाम् चर्यां चरमाणो व्यवलोकयति स्म। पंचस्कन्धाः तांश्च स्वभावशून्यान् पश्यति स्म। इह शारिपुत्र रूपं शून्यता शून्यतैव रूपम्। रूपा न पृथक् शून्यता शून्यताया न पृथक् रूपम्। यद्रूपं सा शून्यता या शून्यता तद्रूपम्। एवमेव वेदना संज्ञा संस्कार विज्ञानानि। इह शारिपुत्र सर्वधर्माः शून्यता लक्षणा अनुत्पन्ना अनिरुद्धा अमला न विमला नोना न परिपूर्णा। तस्मात् शारिपुत्र शून्यतायां न रूपम् न वेदना न संज्ञा न संस्कारा न विज्ञानम् न चक्षुश्रोत्र घ्राण जिह्वा कायमनांसि न रूप शब्द गंधरस स्पष्टव्य धर्माः न चक्षुर्धातुः यावन्न मनोधातुः न विद्या न विद्या न विद्याक्षयो न विद्याक्षयो यावन्न जरा मरणम् न जरा मरणक्षयो न दुःख समुदय निरोध मार्गाः न ज्ञानम् न प्राप्तित्वम्। बोधिसत्त्वस्य प्रज्ञा पारमिताम् आश्रित्य विहरति अचित्तावरणः। चित्तावरणनास्तित्वात् अत्रस्तो विपर्यासातिक्रान्तो निष्ठनिर्वाणः। तद्व्यवस्थिताः सर्वबुद्धाः प्रज्ञा पारमिता आश्रित्यानुत्तरां सम्यक् सम्बोधिम् अभिसम्बुद्धाः। तस्मात् ज्ञातव्यः प्रज्ञा पारमिता महामन्त्रः महाविद्यामन्त्रः अनुत्तरमन्त्रः असमसममन्त्रः सर्वदुःखप्रशमनः सत्यम् अमिथ्यात्वात् प्रज्ञा पारमितायाम् उक्तो मन्त्रः गते गते पारगते पारसंगते बोधिः स्वाहा इति प्रज्ञा पारमिता हृदयसूत्रम् समाप्तम्।